पुष्प माल्यादीनि अगरबत्ती वाढायची। धूपाय नमः, दीपाय नमः, नौकापूजनं नौकानिवेदाभ्यो नमो नमः समर्पयामि। नैवेद्य पाणी सोडायचं। नैवेद्यं गुड नैवेद्यं प्राणाय नमः, प्राणाय नमः, वेदाय नमः, वमनाय नमः, ब्रह्मणे नमः। नमस्कारार्थे प्रदक्षिणाम्। यानि कानि च पापानि अपराधसहस्रामूर्धं मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत्पूज्यं परिपूर्णं तस्मात् कारणभावेन यश प्रसादनं मोक्षापूजा क्रियादिषु न्यूनं सम्पूर्णताय नमो नमः। नौकादेवता नौकापूजनं नौकाशुचीकरणं एतां यथावतः दोन्ही हात लांब करायचे। आवाहनं न जानामि न जानामि तवार्चनं मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत्पूजितं परिपूर्णं तस्मात् कारणभावेन यश प्रसादनं मोक्षापूजा। माधवाय नमः, गोविंदाय नमः, विष्णवे नमः, वामनाय नमः, श्रीधराय नमः, उपेन्द्राय नमः, हरे नमः, श्रीकृष्णाय नमः। नारळाची पूजा गंध, फुल, पाणी घे। पाणी।